कामहृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुर्यन्नादपरिणता तरुणी शम्पालता सवर्णम् सम्पादयितुं भगवज्वरचिकित्साम् निम्पामि मनसि किञ्चन सम्पातकरोहि सिन्धपैतद्यम् अनुहितकुचकाठिन्याम् अधिवर्षपीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनन्दब्रह्मतत्त्वबोधिशिलाम् ऐक्षिषिमाशाङ्कुशधरां सान्तम् विस्मयादवृत्तान्तम् अधिकाञ्चिनिगमवाचा सिद्धान्तम् शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुला आद्याम् विस्फूर्तिमाद्रिये विद्याम् मूको बीजविलदुर्गतिशोको विस्मरति अक्षरम् भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपम् कञ्चन काञ्ची विहारधौरेयम् पञ्चशरीयम् शम्भोः वञ्चन वैदग्ध्यमूलमवलम्बे परिणतिवतीम् चतुर्धा कदलीम् सुधियाम् समेत्य सौषुम्नीम् पञ्चाशदर्णकल्पितशिल्पाम् ताम् नमामि कामाक्षी आदिक्षन् मम गुरुराट् आदिक्षान्ताक्षरात्मिकाम् विद्याम् स्वादिष्टचापदण्डाम् नेदिष्टामेव कामपीठगताम् दुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकल जगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायाम् सेमवती यतिमनस्सु भूमवती शामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायाम् कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्राम् धुनोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सहायतिरकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्भसम्पत्कोशगृहम् भाति काञ्चीदेशगतम् स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडद्वारण्यम् करदलितकुसुम्भसंवृतारुण्यम् कलये नवतारुण्यम् कम्पालरसीति किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलाम् करवाणि पारणामक्ष्णोः आनन्दपाकभेदान् अरुणिमपरिणाम गर्वपल्लविताम् मानसृणिपाशकार्मुकपाणिममुम् कमपि कामपीठगतम् येन धरकोणचूडम् शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः बिम्बाधरचुम्बि मन्दहासमुखी संबाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमय ललित पौष्पपर्यन्ते अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम् रक्ष्योऽस्मि कामपीठिलासिकया घनकृपाम्बुराशिकया श्रुतियुवति कुन्दली मणिमालिकया तुहिनशैलबालिकया लीये पुरहर जाये माये तव तरुण पल्लवच्छाये चरणे चन्द्राभरणे काञ्ची शरणे नटाति संहरणे मूर्तिमति मुक्तिबीजे मूर्ति सवतित चकोर साम्राज्ये मोदित कम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपरोजबिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं
पुरमथन पुण्यकोटि कुञ्चित कविलोकसूक्तिरसदाटी मनसि मम कामकोटि विहरतु करुणा विपाक परिपाटी तुटिलं चटुलं मृदुलं मृदुलं कचनयन जगन चरणेषु अवलोकितम् अवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्युन्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेरिमं कमपि करशिवोल्लासम् विधातृविषये कात्यायनि कालिकामरोचदये भारति भैरवि भद्रे शान्तिनि शान्तवि शिवे स्तुवे भवति मालिनि महेशशालिनि काशी केलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनकालिनि कपालिनि नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवरुणेशः कामाक्षि शूलपाणेरे कामालसमये यज्ञदीक्षायां वेदण्डकुम्भडम्बरवैदण्डिककुशभरार्थमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः मणिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिनद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पामूलमस्मदनुकूलाम् परिचितकम्पातीरम् पर्वतराजन्यसुकृतसन्नामम् परगुरकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम् दर्दमदरस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः मदचलतमालपत्रा वसलितपत्रा करादृतकलित्रा विहरति कुलिन्द्रयोषा कुञ्जाभूषा फणीन्द्रकृतवेषा अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधे भैरव मण्डली श्रवसि शङ्खकुण्डली प्रणतजनता प्रवर्गा कृतसंसर्गा ससिंह संसर्गा कामा